बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेली भुवे कामाक्ष्या घनसारपुञ्जरजसे कामद्रुहश्चक्षुषां मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे सध्रीचे नवमल्लिकासु मनसां नासाग्रमुक्तामणे आचार्याय मृणालकाण्डमहसां नैसर्गिकाय त्विषे स्वार्थुन्यासः युध्वने हिमरुचे अर्धासनाद्यासिने कामाक्ष्या स्मितमञ्जरी धवलिमा द्वैताय तस्मै नमः कर्पूरद्युतिचातुरीमतितराम् अल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दंशाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्यां मृदुलस्मितां शुलहरी कामप्रसूरस्तु मे या पीनस्तनमण्डलोपरिलसत्कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिशुज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिशुभ्यालोलहंसायते कामाक्ष्या शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेतिमा येषां सन्ततमारुरुक्षति तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्भुरप्यसुलभाम् अन्तेव सत्प्रक्रियां कामाक्ष्या ममतां हरन्तु ममते हासत्विषामङ्कुराः आशासीमसु सन्ततं विदधति नैषाकरीं या क्रियां काशानामभिमानभङ्गकलना कौशल्यमा बिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मषा क्लेशापायकरी चकास्तिलहरी मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभोर्जगत्त्रयजय प्राकट्यमुद्रानिधेः यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते शम्भोर्या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिनी कृतमृदुस्यन्दां कलिन्दात्मजां कल्माषीकुरुते कलङ्कसुषमां कण्ठस्थलीचुम्बिनीं कामाक्ष्या स्मितकन्दली भवतु नः कल्याणसन्दोहिनीम् जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततं गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मत्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ती सदा स्वाभाव्यादधराश्रितापि नमताम् उच्चैर्दिशन्ति गतिं कामाक्षि स्फुटमन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा वक्तश्रीसरसी जले तरलितभ्रुवल्लिकल्लोलिते कालिं नादधती कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमा बिभ्रति कामाक्ष्या स्मितचातुरी मम मनः कातर्यमुन्मूलयेत्
नित्यं बाधितबन्धुजीवमधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारमप्याश्रिता या वैमल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सा मन्दहासप्रभा द्रुह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यमाबिभ्रति यान्ति चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेङ्खनं ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलङ्कषा कुर्वती कामाक्ष्या स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातु कर्दमरुचा कल्माषतां बिभ्रति हंसौघैरिव कुर्वती परिचितं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्भोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्पुल्लस्तबका इव प्रसृमरा मूर्ताः प्रसादा इव वाक्पीयूषकना इव त्रिपदगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे बन्धुरदन्तपत्रकुहना व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रिङ्खत्प्रसूनायिता कामाक्षि स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितो नासाग्रमुक्ता मणिः येषां दीन इवाधिकण्ठमयते हारः करालम्बनं येषां बन्धुरिवोष्टयोररुणिमा धत्ते स्वयं रञ्जनं कामाक्ष प्रभवन्तु ते मम शिवोल्लासाय हासाङ्कुराः या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवं बिम्बं चान्द्रमसञ्च वञ्चयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात् पुरः पुनरिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठं वेपयति भ्रुवौ कुटिलयत् आनम्रयत्याननं तां वन्दे मृदुहासपूरसुषमां एकाम्रनाथप्रिये वक्त्रेन्दोस्तव चन्द्रिका स्मितरुचिर्वल्गुस्फुरन्ती सतां स्याच्चेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषां सदा रुचिङ्गाहते बिम्बोष्टद्युमनिप्रभास्वपि च यद्बिम्बोकमालम्बते सादृश्यं कलशाम्बुधेर्वहति ते कामाक्षि मन्दस्मितं शोभामोष्टरुचाम्भविद्रुमभवाम् एतद्भिदां ब्रूमहे एतस्मादुदितं पुरा किल पपौ शर्वः पुरा नः पुमान् एतन्मध्यसमुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषिचञ्चला स्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीधितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदाभ्रशकला व्यापारमातन्वते क्षीरं दूरत
एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सह पाठवीधिमयतां मन्दस्मितैर्मञ्जुलैः किञ्चेयन्तु भिदास्ति दोहनवशात् ये तत्तु सञ्जायते कामाक्षि स्वयमर्थितं प्रणमतां ये त्यक्तु दोदुह्यते कर्पूरैरमृतां शुभिर्जननिते कान्तश्च चन्द्रातपैः मुक्ताहारगुणैः मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्ममतापशान्तिविधये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तबकायते जननिते मन्दस्मितां शुच्छटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहो वल्गुर्वीक्षणविभ्रमव्यतिकरो वासन्तमासायते बिम्बोष्णद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे पुल्लन्मल्लिपिनद्धहल्लकमयी मालेवया पेशला श्रीकाञ्चीश्वरि मारमर्दितुरुरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षि स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगतीम् आलोक्य चैनामहो कामं खेलति नीलकण्ठहृदयं कौतूहलान्दोलितम् प्रेङ्खत्प्रौढकटाक्षकुञ्जकुहरेष्वत्यच्छगुच्छायितं वक्त्रेन्दुच्छविसिन्धुबीचिनिचये फेनप्रतनायितं नैरन्तर्यविजृम्भितस्तनतटे नैचोलपट्टायितं कल्माषं कबलीकरोतु मम ते कामाक्षि मन्दस्मितं पीयूषं तव मन्धरस्मितमिति व्यर्थैव सापप्रथा कामाक्षि ध्रुवमीदृशं यदि भवेत् एतत् कथं वा शिवे मन्दारस्य कथा लवन्न सहते मत्नाति मन्दाकिनीम् इन्दुं निन्दति कीर्तितेऽपि कलशी पाथोऽधिमीर्ष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमा विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् आह किं जातमनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतशीतलयन्तु नः पशुपतेः आनन्दजीवातभो नम्रानान्नयनाध्वसीमसुशरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहा करखलीकारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवनक्षेमङ्करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुहा द्वेषोद्घोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलं कुन्दस्पर्धनचुञ्चवस्तव शिवे मन्दस्मितप्रक्रमाः ये कामाक्षि समस्तसाक्षिनयनं सन्तोषयन्तीश्वरं कर्पूरप्रकरा इव प्रसृमराः पुंसामसाधारणाः कम्रेण स्नपयस्व कर्मकुहना चोरेण मारागम
व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षि स्मितकन्दलेन कलुषस्फोटक्रियाचुञ्चुना कारुण्यामृतबीचिका विहरण प्राचुर्यधुर्येण माम् त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितो नैषाकरः शीकरः किञ्च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिभ्भो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशमः सम्पर्कतप्तं मिलत् पङ्कं शङ्करवल्लभे मम मनः काञ्चीपुरालङ्क्रिये अम्ब त्वन्मृदुलस्मितामृतरसे मन्त्वा विधूय व्यथाम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुमाकाङ्क्षति नम्राणान्नगराजशेखरसुते नाकालयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यदारः किरन् आगच्छन्तमनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमा न विभ्रमविधिः कन्दर्पदर्पप्रसूः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषं यन्द्रष्टुं विहिते करग्रह उमे शम्भुस्त्रपामीलितं स्वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुमशक्यमेव मनसा मूढस्य मे चक्षुषो मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियं ज्योत्स्नाकान्तिभिरेव निर्मलतरं नैषाकरं मण्डलं हंसैरेव शरद्विकाससमये व्याकोचमम्भोरुहं स्वच्छैरेव विकस्वरैरुडुघनैः कामाक्षि बिम्बं दिवः पुण्यैरेव मृदुस्मितैस्तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविधुन्तुदेन रभसात् आस्वाद्यमाने नवप्रेमाडम्बरपूर्णिमा हिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां मुहुरिमाम् उन्मीलनं जग्मुषीं चेतशीलयते चकोरचरितं चन्द्रार्धचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यास्पृशामङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्केशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्दामया शुण्डया सूनुस्तेऽपि सशङ्कयाशु कुहना दन्तावळग्रामणीः गाढाश्लेषविमर्दसम्भ्रमवशात् उद्दाममुक्ता गुणा प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे खेलतु कामकोटिहृदये सान्द्रस्मितां शुच्छटा मन्दारे तव मन्धरस्मितरुचो मात्सर्यमालोक्यते कामाक्षि स्मरशासने च नियतं रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृश्यते
शुद्धानां कथमीदृशी गिरिसुते शुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मध्यते माहेशैश्च जटाकलापनिगलैः मन्दाकिनी नह्यते शीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षि स्मितमञ्जरी तव वचो वैदग्ध्यमुल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिकाम् एकाम्रेशकुटुम्बिनि प्रतिपदं यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेन ते रचयतः काञ्चिद्दशां कौट्मलीम् आस्याम्भोरुहमम्ब किञ्च शनकैः आलम्बते पुल्लताम् आस्तीर्णादरकान्तिपल्लवचये पातं मुहुर्जग्मुषी कामद्रोहिणी मांसलस्मरशरज्ज्वालावलिर्व्यञ्जति निन्दन्ति घनसारहारबलयज्योत्स्नामृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतरां सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतो दोषाकरद्वेषिणी निर्यान्ति मदनारविन्दकुहरान् निर्धूतजाड्यान् नृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युरमीकुबोधघटनाम् अस्मन्मनोमाथिनीं श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिमस्तम्भेरमग्रामणीः कुम्भद्वन्द्वविडम्बिनि स्तनतटे मुक्ताकुथाडम्बरं प्रेङ्खन्तः शरदम्बुदा इव शनैः प्रेमानिलैः प्रेरिता मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्थरं श्रीकामाक्षि तव स्मितांशुनिकराः श्यामायमानश्रियो नीलाम्बोधरनैपुणीं तत इतो निर्निद्रयन्त्यञ्जसा व्यापारं चतुराननैकविवृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं करेण सततं वागूर्मिकल्लोलिता उत्फुल्लं धवलारविन्दमधरीकृत्य स्फुरन्ति सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण महसा कल्माशयत्याननं श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते आलिङ्गत्यतिपीवरां स्तनतटीं बिम्बाधरं चुम्बते प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतरां वैषद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षि स्मितकन्दलैस्तव तुलाम् आरोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्ना दशां लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विपग्रामण्यः श्रुतिचामरैस्तरुणिमा स्वाराज्यबीजाङ्कुरैः आनन्दामृतसिन्धुबीजिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मथानमन्दहसितैः मत्कं मनः कल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटा चञ्चच्छोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वैदग्ध्यमुपैति शङ्करजटा कान्तारवाटीपतत् स्वर्वापि पयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुला
सन्नामैकजुषा जनेन सुलभं संसूचयन्ति शनैः उत्तुङ्गस्य चिरादनुग्रहतरोरुत्पत्स्यमानं फलं प्राथम्येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षि स्मितचातुरी तव मम क्षेमङ्करी कल्पताम् धानुष्काग्रसरस्य लोलकुटिलभ्रूलेखया बिभ्रतो लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननि ते मन्दस्मितप्रक्रमो वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियाम् यन्नाकम्पतकालकूटकबलीकारे चुचुम्बे नयत् ग्लान्या चक्षुषिरूषितानलशिखे रुद्रस्य तत्तादृशं चेतो यत्प्रसभं स्मरज्वरशिखिज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितांशुकणिका हेलाभवं प्राभवम् संभिन्नेव सुपर्वलोकतटिनी वीचिचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना कालिं नाकचरोचिषां व्यतिकरे काञ्चिद्दशामश्नुते जानीमो जगदीश्वरप्रणयिनि त्वन्मन्दहासप्रभां श्रीकामाक्षि कुमुद्वतीमभिनवाम् एषा यतः सर्वदा आस्येन्दोरवलोकने पशुपतेः अभ्येति सम्पुल्लतां तन्द्रालुस्तदभाव एव तनुते तद्वैपरीत्यक्रमं यान्ति लोहितभावमभ्रतटिनी धातुच्छटाकर्दमैः भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षि स्मितरोचिषा समदशाम् आरोढुमाकाङ्क्षते श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिग्मतां शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च यथा तथा मलिनतां धत्ते च मुक्तामणिः त्वन्मन्दस्मितमञ्जरीं प्रसुमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते अस्माकं न धुनोति तापमधिकं धूनोति नाभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो भयममी केनेति नो विद्महे नम्रस्य प्रणयप्ररोहकलहच्छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते बन्धूकप्रसवश्रियं जितवतो बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसितत् ज्योत्स्नावयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतः तत्पालनं तन्वते उद्भूतस्य जलान्तरादविरतं तद्धूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मन्या जगन्मण्डले लोकं हासयितुं किमर्थमनुषं प्राकाश्यमातन्वते मन्दाक्षं विरहय्यवस्तु विभवं मन्दारचन्द्रादयः
क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षिमलक्षमोदयनिधेः किञ्चिद्भिदां ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं श्रीकाञ्चीपुररत्नदीपकलिके तान्येव विश्वान्तरे चाकोराणि चराचरेश्वरि परं धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वते शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रधां धूनयन् रागव्यञ्जनपेशलोऽपि गिरिशे वैमल्यमुल्लासयन् लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लास कथं वर्ण्यते श्रोणीचञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षमलनं मन्दाक्षवीक्षाचनं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयत्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसितज्योतिप्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणि प्रागल्भ्यमभ्येयुषे चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते ज्योत्स्ना किन्तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना सन्तापोऽपि निवार्यते नववचः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यङ्गुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्या स्मितदीधितेर्विशदिमा नैसर्गिको भासते प्राकाश्यं परमेश्वरप्रणयिनि त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममतामयि च क्षणीमक्षयां यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयन् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयन् कामाक्षि स्मितमञ्जरी तव कथङ्कारं मया कथ्यते संक्रुद्धद्विजराजकोऽप्यभिरतं कुर्वन् द्विजैः सङ्गमं वाणीपद्धति दूरगोऽपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरसस्यन्दो मयि स्यन्दताम् श्रीकामाक्षि महेश्वरे निरुपमप्रेमाङ्कुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मोज्ञासुरनिं नगाञ्च कलिकाम् इन्दोश्च तां निन्दति ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकरा
ये वैषद्यदशाभिशेषसुभगास्ते मन्दहासाङ्कुराः कामाक्ष्यः सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी गुम्फनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां शुनिकरा दक्षान्तके वीक्षणे मन्दाक्षग्रहिला हिमद्युतिमयूखाक्षेपदीपाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुणद्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतलशीतलानि मधुरान्येतानि भूतानि ते गाङ्गानीव पयांसि देवि पटलान्यल्पस्मितज्योतिषां येनः पङ्कपरम्परामलिनताम् एकाम्रनाथ प्रिये प्रज्ञानात् सुतरां मदीयदिशनां प्रक्षालयन्तु क्षणात् अश्रान्तं परतन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलतिप्रियस्य वदनालोके समाभाषणे श्लक्ष्णे कुट्मलतिप्ररूढपुलके चाश्लेषणे पुल्लति किन्त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्धं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्विन्नैकटिकं गिरो मधुरिमाभ्यासाय नव्यं पयः श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकं भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवे विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारना जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी सूतिष्वेतिमकन्दलस्य वसति शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथो निधेः वाटिका च नकौसुमी मधुरिमस्वाराज्यलक्ष्म्यास्तवा श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी उत्तुङ्गस्तनमण्डलस्य बिलसल्लावण्यलीला नटी रङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिर्बिम्बोष्टकान्त्यङ्कुरैः चित्राविद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम् जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव कराः साङ्कुरास्ते हठात् आलोकेन निहन्युरन्धतमसस्तोमस्य मे सन्ततिम् स्वाभाव्यात्तव वक्त्रमेव ललितं सन्तोषसम्पादनं शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपातीकृतम् अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलं कर्तुं कर्मलयं च निर्मलतमां कीर्तिं लभन्तेतरां सूक्तिं पक्ष्मलयन्ति निर्मलगुणां यत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः
आकर्षन्नयनानि नाकिसदसां शैत्येन संस्तम्भयन् इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन् हिंसन् संसृतिडम्बरं तव शिवे हासावयामान्त्रिकः श्रीकामाक्षि मदीयतापतमसो विद्वेषणे चेष्टताम् क्षेपीयः क्षपयन्तु कल्मषभयान्यस्माकमल्पस्मितज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षिरोचिष्णवः पीडाकर्मठकर्मघर्मसमयव्यापारतापानल श्रीपातानमहर्षवर्षणसुधा स्रोतस्विनी श्रीकराः श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभं दौर्गत्यप्रसरास्तमः पटलिका साधर्म्यमाबिभ्रते किं किं कैरवसाहचर्यपदवीरीतिं विधत्ते पदं मन्दारादिषु मन्मधारि महिषि प्राकाश्यरीतिं निजां कादाचित् कथयाभिशङ्क्य बहुशो वैषद्यमुद्रागुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम् इन्धाने भववीतिहोत्र निवहे कर्मौघचण्डानिलप्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रखेलनजुष शृङ्गारमुद्रा सखी लीलाजातरते सुखेन नियमस्नानाय मेनात्मजे श्रीकामाक्षि सुधामयीव शिशिरा स्रोतस्विनी तावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ते मधुरस्मिता मरधुनी कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मथमरुल्लोलेषु येषु स्फुटं प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः चेतः क्षीरपयोधिमन्थनचलद्रागाख्यमन्धाचला क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां स्वादं स्वादमुदितकौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत्यानन्दवीचिमयी आलोके तव पञ्चसायकरिपोरुद्दामकौतूहला प्रेङ्खन्मारुतघट्टनप्रचलितात् आनन्ददुग्धाम्बुदेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा सूक्तिशीलयते किमद्रितनये मन्दस्मितात्ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेस्तु मन्दस्मितम् इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमीं श्रीकामाक्षि न पारमार्ध्यसरणिस्फूर्तौ निधत्ते पदम् क्रीडालोलकृपासरोरुहमुखे सौधाङ्गणेभ्यः कवि श्रेणीवाक्परिपाटिकामृतझरी सूते गृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तवा श्रीकामाक्षि मनोज्ञमन्दसहितज्योतिःकलेभ्यो नमः आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविं कामाक्ष्यां मृदुलस्मितांशुलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचिमयीम्
इमां पञ्चशतीं यस्तु नित्यं भक्तियुतः पठेत् श्रीकामाक्षि भवेत् तस्य प्रसन्ना च वरप्रदा श्रीकाञ्चीनगरी कामकोटिपीठाधिपः प्रभुः जीयाज्जगद्गुरुः सैषः श्रीमूकेन्द्रसरस्वती इति श्रीमूकपञ्चशतीलोनि मन्दस्मितशतकं समाप्तम्।